श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामल कान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्प समाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमान वपुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र दंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राणप्रयाण भवभीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो। यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् शुभकरम् भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितम् श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम् सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमानव पुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम्। प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथगज संहति सिंहदंष्ट्राभीतस्य दुष्टमतिदैत्य भयङ्करेण प्राणप्रयाण भवभीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयोग सकलेप्सित नित्यकर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनम् परवशम् चकितम् दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् शुभकरम् भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम् सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्थितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्य मानव पुषः सकलार्थितस्य। प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्रतीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघबीजमनन्त कर्म शाखायुतं कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राणप्रयाण भवभीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकार कुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रं सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता। लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि संघट्टिताङ्घ्रि कमलामल कान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्प समाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमान वपुषः सकलार्थितस्य प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्र दंष्ट्राकराल विषदग्ध विनष्ट मूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राणप्रयाण भव भीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् शुभकरम् भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितम् श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम् सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्य मानव पुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथगज संहति सिंहदंष्ट्रा भीतस्य दुष्टमतिदैत्यभयङ्करेण प्राणप्रयाण भवभीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयोग सकलेप्सित नित्यकर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनम् परवशम् चकितम् दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् शुभकरम् भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितम् श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम् सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रह ग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्थितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्य मानव पुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राण प्रयाण भव भीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकार कुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञ मधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पद सरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रं सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामल कान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्प समाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमान वपुषः सकलार्थितस्य प्राणप्रयाण भव भीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्र दंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राणप्रयाण भव भीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनम् परवशम् चकितम् दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकार कुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास। भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् शुभकरम् भुवि शङ्करेण। एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितम् श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम् सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमानव पुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राणप्रयाण भवभीति निवारणेन। लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयोग सकलेप्सित नित्यकर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनम् परवशम् चकितम् दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रम् कृतम् शुभकरम् भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रम् सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रिकमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्थितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्य मानव पुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्रतीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारजालपतितस्य जगन्निवास सर्वेन्द्रियार्थबडिशाग्रझषोपमस्य प्रोत्कम्पितप्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारवृक्षमघबीजमनन्तकर्मशाखायुतम् कर्णपत्रमनङ्गपुष्पम् आरुह्य दुःखजलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारदावदहनाकुलभीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्मसरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारसागरनिमज्जनमुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लादखेदपरिहारकृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथगज संहति सिंहदंष्ट्राभीतस्य दुष्टमतिदैत्यभयङ्करेण प्राणप्रयाणभवभीतिनिवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयोगसकलेप्सितनित्यकर्म सम्प्राप्य दुःखसकलेन्द्रियमृत्युनाश सङ्कल्पसिन्धुतनया कुचकुङ्कुमाङ्ग लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्जमधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रं सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्रमरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनिपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार कूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्प समाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमान वपुषः सकलार्थितस्य प्राण प्रयाण भव भीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्ट मूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतम् कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार यूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राण प्रयाण भव भीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहु तर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतम् माम् एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृत विवेक महाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकार कुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन्। वामेतरेण वरदाभयहस्तमुद्राम्। लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रं सम्पूर्णम्। श्रीमत्पयोनिधिनिकेतन चक्रपाणे भोगीन्द्र भोगमणिरञ्जित पुण्यमूर्ते योगीश शाश्वत शरण्य भवाब्धिपोता लक्ष्मी नृसिंह मम देहि करावलम्बम्। ब्रह्मेन्द्र रुद्र मरुदर्क किरीट कोटि सङ्घट्टिताङ्घ्रि कमलामलकान्तिकान्त लक्ष्मीलसत्कुच सरोरुह राजहंस लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर विशाल कराल काल नक्रग्रहग्रसन निग्रह विग्रहस्य मग्नस्य रागलसदूर्मिनि पीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार घोर गहने चरतो मुरारे मारोग्र भीकर मृग प्रवरार्धितस्य आर्तस्य मत्सर निदाघ निपीडितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारकूपमति घोरमगाधमूलम् सम्प्राप्य दुःखशत सर्पसमाकुलस्य दीनस्य देव कृपया शरणागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार भीकर करीन्द्र कराभिघात निष्पीड्यमानव पुषः सकलार्थितस्य प्राणप्रयाण भवभीति समाकुलस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सर्प विषदष्ट भयोग्र तीव्रदंष्ट्राकराल विषदग्ध विनष्टमूर्तेः नागारिवाहन सुधाब्धि निवास शौरे लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार जालपतितस्य जगन्निवास सर्वेन्द्रियार्थ बडिशाग्रझषोपमस्य प्रोत्कम्पित प्रचुरतालुकमस्तकस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार वृक्षमघ बीजमनन्त कर्म शाखायुतं कर्णपत्रमनङ्ग पुष्पम् आरुह्य दुःख जलधौ पततो दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार दावदहनाकुल भीकरोग्रज्वालावलीभिरभिदग्धतनूरुहस्य त्वत्पादयुग्म सरसीरुहमागतस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार सागर निमज्जन मुह्यमानम् दीनं विलोकय विभो करुणानिधे माम् प्रह्लाद खेद परिहार कृतावतार लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसारयूथ गज संहति सिंहदंष्ट्राभीतस्य दुष्टमति दैत्य भयङ्करेण प्राणप्रयाण भवभीति निवारणेन लक्ष्मी नृसिंह मम देहि करावलम्बम्। संसार योग सकलेप्सित नित्य कर्म सम्प्राप्य दुःख सकलेन्द्रिय मृत्युनाश सङ्कल्प सिन्धुतनया कुच कुङ्कुमाङ्क। लक्ष्मी नृसिंह मम देहि करावलम्बम्। बद्ध्वा गले यमभटा बहुतर्जयन्तः कर्षन्ति यत्र भवपाशशतैर्युतं माम्। एकाकिनं परवशं चकितं दयालो लक्ष्मी नृसिंह मम देहि करावलम्बम्। अन्धस्य मे हृतविवेकमहाधनस्य चोरैर्महाबलिभिरिन्द्रियनामधेयैः मोहान्धकारकुहरे विनिपातितस्य लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मीपते कमलनाभ सुरेश विष्णो यज्ञेश यज्ञमधुसूदन विश्वरूप ब्रह्मण्य केशव जनार्दन वासुदेव लक्ष्मी नृसिंह मम देहि करावलम्बम्। प्रह्लाद नारद पराशर पुण्डरीक व्यासाम्बरीश शुक शौनक हृन्निवास भक्तानुरक्त परिपालन पारिजात लक्ष्मी नृसिंह मम देहि करावलम्बम्। एकेन चक्रमपरेण करेण शङ्खम् अन्येन सिन्धुतनयामवलम्ब्य तिष्ठन् वामेतरेण वरदाभयहस्तमुद्राम् लक्ष्मी नृसिंह मम देहि करावलम्बम्। लक्ष्मी नृसिंह चरणाब्ज मधुव्रतेन स्तोत्रं कृतं शुभकरं भुवि शङ्करेण। एतत् पठन्ति मनुजा हरिभक्तियुक्ताः ते यान्ति तत्पदसरोजमखण्डरूपम्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीलक्ष्मीनृसिंहकरावलम्बस्तोत्रं सम्पूर्णम्।